संघातयति हन्तिकं वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि ते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्य अन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदाह्योऽयम् अक्लेद्यो शोष्य एव च नित्यः सर्वगतस्थाणुः अचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विधि वैनं नानुशोचितुमर्हसि अथ त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युः कार्येऽर्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आशृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देहि नित्यमवानि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेयं ततो दुःखतरं नु किं हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीं तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि एषा ते विहिता साङ्ख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन बहुशाखाह्यनं ताश्च बुद्धयो व्यवसायिनां यामिमां पुष्पितां वाचं प्रवदन्त्यविपश्चितः वेदवादरताः पार्थ नान्यदस्तीति वादिनः कामात्मानस्वर्गपराः जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तयापहृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मवान् यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन कर्मफलहेतुर्भोः मा ते सङ्गोऽस्त्वकर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्यो समो भूत्वा समत्वं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगा धनञ्जय बुद्धौ शरणमन्विच्छ कृपणः फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलं कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धा विनिर्मुक्ताः पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तथा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यथा स्यास्यति निश्चला समाधावचला बुद्धिः तदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितदिक् किं प्रभाषेत किमासीत व्रजेत किं श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा
प्रतिष्ठितां यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्तेषुपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽपि जायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तैस्तु विषयानीन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशो बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयता शान्तिः अशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावमिवाम्भसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागर्ति संयमे यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः आपूर्यमानमचलप्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान् यः सर्वान् पुमां चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। ओम श्री गोपाल कृष्ण भगवान। अथ तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव स्वामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् विविधानिष्टा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेवं सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। यस्त्विन्द्रियाणि मनसा नियम्यारभते अर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते। नियतं कुरु कर्मत्वं कर्म ज्याह्यो ह्यकर्मणः शरीरयात्रा पिचते
न प्रसिद्ध्येद कर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर सह यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वा मेषवोस्त्विष्ठकामधुक् देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्त श्रेयः परमवाप्स्यत इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः तैर्दत्तानप्रदायैभ्यो यो भुङ्क्तेस्तेन एव सः यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः ते द्वदं भुजन्ते पापा एव चन्द्यात्मकारणात् अन्नाद् भवन्ति भूतानि पर्जन्यादन्न सम्भवः यज्ञाद् भवति पर्जन्यो यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितं एवं प्रवर्तितं चक्रं नानुवर्तयति हयः अघायुरिन्द्रियारामो मोघं पार्थ स जीवति यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृतेनार्तो नाकृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषः कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थासि कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि यदि ह्यहं न वर्तेयं जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः उत्सेदेयुरिमे लोका न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्यामुपहन्यामि मा प्रजाः सक्ताः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद्विद्वांस्तथा सक्तश्चिकीर्षुर्लोकसङ्ग्रहम् न बुद्धिभेदं जनयेदज्ञानां कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः गुणागुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढा सज्जन्ते गुणकर्मसु तान् कृष्णविदो मन्दान् कृष्णविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः ये मे मतमिदं नित्यमनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये त्वेतदभ्यसूयन्तो नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढांस्तां तान् विद्धि नष्टान् चेतसः सदृशं चेष्टते स्वस्य प्रकृते ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्नवशमागच्छेत् तौ ह्यस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः श्रीभगवानुवाच
काम एष क्रोध एष रजो गुणसमुद्भवः महाशनो महापाप्मा विध्येन मिह वैरिणं धूमेनाव्रियते वह्निर्यथादर्शे मलेन च यथोल्पेनावृतो गर्भस्तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेण नलेन च इन्द्रियाणि मनोबुद्धिरस्याधिष्ठानमुच्यते एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनं तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं प्रजहि येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुरिन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिर्यो बुद्धिर्परतस्तु सः एवं बुद्धे परं बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः अथ चतुर्थोऽध्यायः। श्री गोपाल कृष्ण भगवान की जय। श्री परमात्मने नमः। अथ चतुर्थोऽध्यायः ज्ञानयोगः। श्री भगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययं विवस्वान् मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत् एवं परम्परर्षयो विदुः सकालेनेह महता योगो नष्टः परन्तप स एवायं मया तेद्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं हेतदुत्तमम्। अर्जुनमुवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयाम् त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि त्वं वेत्त परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतरागभयक्रोधाः मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा पूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्य कर्तारमव्ययं न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात् कर्मण्योऽपि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृष्णकर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणां तमाहुः पण्डितां बुधाः त्यक्त्वा कर्म
कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्याभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यत चित्तात्मा त्यक्तः सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषं यदृच्छालाभसन्तुष्टः द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्मज्ञावपरे यज्ञं यज्ञेनैवोपजुह्वति श्रोत्रादीनेन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयानन्ये इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्तपोयज्ञाः योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतया संशितव्रताः अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञविदः यज्ञक्षपितकल्मषाः यज्ञशिष्टामृतभुजः यान्ति ब्रह्म सनातनं नायं लोकोक्तयज्ञस्य कुतोऽन्यत् कुरु सत्तमम् एवं बहुविधा यज्ञाः वितता ब्रह्मणो मुखे कर्मजान् विद्धितान् सर्वान् एवं ज्ञात्वा विमोक्षसे श्रेयान् द्रव्यमयाद् यज्ञात् ज्ञानयज्ञः परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यथो मयि अपि चेतसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि यथैदांसि समिद्धोऽग्नि भस्मसात् कुरुते अर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तस्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अज्ञाश्च श्रद्धानाश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परः न सुखं संशयात्मनः योगसन्न्यस्तकर्माणां ज्ञानसञ्छिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मादज्ञानसम्भूतं कृतुस्तं ज्ञानसिनात्मनः चित्वैनं संशयं योगम् आतिष्ठोत्तिष्ठ भारत ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञानयोगो नाम चतुर्थोऽध्यायः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचि। श्री गोपाल कृष्ण भगवान की जय। श्री केदारानंद स्वामी जी महाराज की। अथ पंचमोऽध्यायः कर्मसन्न्यासयोगः। अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योरेययेतयोरेकं तन्मे ब्रूहि सुनिश्चितं। श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। ज्ञेयस्य नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते।
साङ्ख्ययोगौ पृथग्बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलं यत् साङ्ख्यै प्राप्यते स्थानं तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति सन्न्यासस्तु महाबाहो दुःखमाप्तुमयो गतः योगयुक्तोन्मुनिर्ब्रह्मा अचिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णान् उन्मिषन् निमिषत इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यतेन स पापेन पद्मपत्रमिवाम्भसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते नादत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तदज्ञानं येषां नाशितमात्मनः तेषामादित्यवज्ञानं प्रकाशयति तत्परं तद्बुद्धयस्तदात्मानं स्तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि शुनि चैव स्वपाके च पंडिताः समदर्शिनः इहैव तैर्जितः सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न प्रहृष्येत् प्रियं प्राप्य नो द्विजेत् प्राप्य च प्रियं स्थिरबुद्धिरसम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत् सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते ये हि संस्पर्शजा भोगाः दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः योऽन्तः सुखोऽन्तराराम तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम् स्पर्शान् कृत्वा बहिर्बाह्यं चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनो बुद्धिर्मुनिर्मोक्षपरायणः विगतेच्छा भयक्रोधो यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति
ఓం తత్సదితి శ్రీమద్భగవద్గీతాసు ఉపనిషత్సు బ్రహ్మ విద్యాయాం యోగశాస్త్రే శ్రీకృష్ణార్జున సంవాదే కర్మ సన్యాస యోగో నామ పంచమోధ్యాయః. హరి ఓం. ఓం శ్రీ గోపాలకృష్ణ భగవానికి జై. శ్రీ కేదారేశ్వర భగవానికి. ఓం శ్రీ పరమాత్మనే నమః. ఆత్మ సంయమ యోగః. శ్రీ భగవానువాచ అనాశ్రిత కర్మ ఫలం కార్యం కర్మ కరోతి యః స సన్యాసీ చ యోగి చ న నిరగ్నిర్న చాక్రియః. యం సన్యాసమితి ప్రాహుః యోగం తం విద్ధి పాండవ నహ్య సన్యస్త సంకల్పః యోగీ భవతి కశ్చన ఆరురుక్షోర్మునేర్యోగం కర్మ కారణముచ్యతే యోగారూఢస్య తస్యైవ శమః కారణముచ్యతే యదా హినేంద్రియార్థేషు న కర్మస్వనుషజ్జతే సర్వసంకల్ప సన్యాసి యోగారూఢస్తదోచ్యతే ఉద్ధరేదాత్మనాత్మానం నాత్మానమవసాదయేత్ ఆత్మైవ హ్యాత్మనో బంధుః ఆత్మైవ రిపురాత్మనః బంధురాత్మాత్మనస్తస్య ఏనాత్మైవాత్మనా జితః అనాత్మనస్తు శత్రుత్వే వర్తేతాత్మైవ శత్రువత్ జితాత్మనః ప్రశాంతస్య పరమాత్మా సమాహితాః శీతోష్ణ సుఖ దుఃఖేషు తథా మానాపమానయోః జ్ఞాన విజ్ఞాన తృప్తాత్మా కూటస్థో విజితేంద్రియః యుక్త ఇత్యుచ్యతే యోగి సమలోష్టాశ్మకాంచనః సుహృన్మిత్రార్యుదాసీన మధ్యస్థద్వేష బంధుషు సాధుష్వపి చ పాపేషు సమబుద్ధిర్విశిష్యతే యోగి యుంజీత సతతం ఆత్మానం రహసి స్థితః ఏకాకీయత చిత్తాత్మా నిరాశీర పరిగ్రహః శుచౌ దేశే ప్రతిష్టాప్య స్థిరమాసనమాత్మనః నాత్యుచ్ఛ్రితం నాతి నీచం చైలాజిన కుశోత్తరం తత్రైకాగ్రం మనః కృత్వా యత చిత్తేంద్రియ క్రియః ఉపవిశ్యాసనే యుంజాత్ యోగమాత్మ విశుద్ధయే సమం కాయ శిరో గ్రీవం ధారయన్నచలం స్థిరః సంప్రేక్ష నాసికాగ్రం స్వం దిశశ్చ నవలోకయన్ ప్రశాంతాత్మా విగతభిః బ్రహ్మచారి వ్రతే స్థితః మన సంయమ్య మచ్చిత్తః యుక్త ఆసీత మత్పరః యుంజన్నేవం సదాత్మానం యోగే నియతమానసః శాంతిం నిర్వాణ పరమాం మస్తం స్థామది గచ్చతి నాత్యైకాంతమనశ్వరః స్వప్నశీలస్య జాగ్రతో నైవ చార్జున యుక్తాహార విహారస్య యుక్తచేష్టస్య కర్మసు యుక్తస్వప్నావబోధస్య యోగో భవతి దుఃఖః యదా వినియతం చిత్తం ఆత్మన్యేవావతిష్ఠతే నిస్పృహ సర్వకామేభ్యః యుక్త ఇత్యుచ్యతే తదా యథా దీపో నివాతస్థః నేంగతే సోమపా స్మృత యోగినో యత చిత్తస్య యుంజతో యోగమాత్మనః యత్రో పరమతే చిత్తం నిరుద్ధం యోగ సేవయా యత్ర చైవాత్మనాత్మానం పశ్యన్నాత్మని తుష్యతి సుఖమాత్యంతికం యత్తత్ బుద్ధిగ్రాహ్యమతీంద్రియం వేత్తి యత్రా న చైవాయం స్థితశ్చలతి తత్వతః యం లబ్ధ్వా చాపరం లాభం మన్యతే నాధికం తతః యస్మిన్ స్థితో న దుఃఖేన గురునాపి విచాల్యతే తం విద్యా దుఃఖ సంయోగ వియోగం యోగ సంహితం స నిశ్చయేన యోక్తవ్యః యోగో నిర్విన్న చేతసా సంకల్ప ప్రభవాన్ కామాన్ త్యక్త్వా సర్వాన్ శేషతః మనసైవేంద్రియ గ్రామం వినియమ్య సమంతతః శనైః శనైరుపరమేత్ బుద్ధ్యా ధృతి గృహీతయా ఆత్మ సంస్థం మనా కృత్వా న కించిదపి చింతయేత్.
यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियम्यैतत् आत्मन्येव वशं नयेत् प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषं युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मपौम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वास्थितिं चञ्चलं हि मनः कृष्ण प्रमाधि बलवदृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करं श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते असंयतात्मना योगः दुष्प्राप इति मे मतिः वश्यस्मान तु यतता शक्यो वाप्तुमुपायतः अर्जुन उवाच अयति श्रद्धयोपेतः योगाच्चलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति कच्चिन्नो भयविभ्रष्टः छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पति एतन्मे संशयं कृष्ण चेत्तुमर्हस्य शेषतः त्वदन्य संशयस्यास्य चेत्ता न ह्युपपद्यते श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्याकृतां लोकान् उषित्वा शाश्वती समाः शुचीनं श्रीमतां गेहे योगभ्रष्टो विजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूयः संसिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल्बिषः अनेकजन्म संसिद्धः ततो याति परां गतिं तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्याचाधिको योगी तस्माद्योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। श्रीभगवानुवाच मय्यासक्तमना पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु ज्ञानं देहं सविज्ञानम् इदं वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यमवशिष्यते मनुष्याणां सहस्रेषु कश्चिद् यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः भूमिरापो नरो वायुः खं मनो बुद्धिरेव च अहङ्कार इत्ययं मे
भिन्ना प्रकृतिरष्टथा अपरेयमितस्त्वन्यां प्रकृतिं विद्धि वेमपरां जीवभूतां महाबाहो ययेदं धार्यते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा एव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दः के पौरुषं नृषु पुण्यो गन्धा पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभा ये चैव सात्विका भावा राजसास्तामशाश्च ये मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि त्रिभिर्गुणमयैर्भावै येभिः सर्वमिदं जगत् तरन्ति ते न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमाः माययापहृतज्ञानार्जुन आर्तुर्युक्तः एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थ अहं स च मम प्रियः उदारः सर्व एवैते ज्ञानी त्वात्मैव मे मतम् आस्तिकः स हि युक्तात्मा मामेवानुत्तमां गतिं बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति समः यो यो यां यां तनुं भक्तः श्रद्धयार्चुतिमिच्छति तस्य तस्याचलां श्रद्धाहते लभते च ततः कामान् मयैव विहितान् अन्तवत्तमपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते माम बुद्धयः परं लोको मामजमव्ययं वेदाहं समतीतानि वर्तमानोऽहं सर्गे यान्ति परं तप येषां च त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ति माश्रित्य यतन्ति ये ते ब्रह्मि तद्विदुः कृष्णम् अध्यात्मं कर्म चाखिलं साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तशेषास्त्रे श्रीकृष्णार्जुनसंवादे विज्ञानयोगो नाम। ओम श्री केदारेश्वर भगवान की जय। ब्रह्म जन्म जगुः विनाशकलिंगं तत्प्रभाकरलिंगं तत्प्रणमामि सदा शिवलिंगं सर्वसुगन्धसुलेपितलिंगं बुद्धिविवर्धनकारणलिंगं सिद्धसुरासुरवन्दितलिंगं तत्प्रणमामि सदा शिव फणिपतिवेष्टितशोभितलिंगं दक्षसुयज्ञविनाशकलिंगं तत्प्रणमामि सदा शिवलिंगं कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहस्थितलिङ्गं सर्वसमुद्भवकारणलिङ्गम् अष्टदरिद्रविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं सुरगुरुसुरवरपूजितलिङ्गं सुरवनपुष्पसदार्चितलिङ्गं परमपदं परमात्मकलिङ्गं तत्प्रणमामि
प्रणमामि सदा शिवलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं लिङ्गाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन समोदते। श्री अन्नपूर्णा माता की, श्री केदारेश्वर भगवान की, श्री केदारानंद स्वामी महाराज की। ओम नमः शिवाय। అభిషేకం చూద్దాం. ఇప్పుడు శివుడి మీద నీళ్లు పోయంగానే మరి అక్కడ టోకన్ ఇస్తారు. ఆ టోకన్ తీసుకొని ఎవరెవరికి నంబర్ వస్తారో వాళ్ళ యజ్ఞం మీద కూక్కోవాలి. ఎందుకోసం అందరూ ఒక దగ్గర కూక్కుంటూ లేదురమ్మా, యజ్ఞం ఒక దంపతులు కాబట్టి ఈ అవకాశాన్ని అందరూ కూడా ఇన్వైట్ చేసుకున్నాలి. మన ఆశ్రమ కమిటీ వాళ్ళకు కూడా మన సామాన్య సారెడ్డి మన లక్షల సాగర్ వీళ్ళందరూ మన పిల్లలందరూ కూడా ఉన్నారు. ముత్యము ఉప సర్పంచ్ అందరూ కూడా సాయకృష్ణ అందరూ కూడా ఆశ్రమ కమిటీ నింపాలనే ఉన్నారు. దీన్ని నిదానంగా మనం ఒక 2 గంటలు మంచిగా అంత మంచి అభిషేకం అంత మంచి దంపతులకు మనం ప్రారంభం చేయడం. మన దేవేందర్ సార్ హైదరాబాద్ నుంచి వచ్చారు, దివాకర్ సార్ అందరూ, జనరల్ సారు, అయ్యగారు అందరూ ఉన్నారు. అది వచ్చారు. మళ్ళీ యజ్ఞం మీద కూకున్నప్పుడు కూడా పని ఉండద్దమ్మా, అంటే ఉండద్దు నాన్న. మీరు పురుషులందరికీ చెప్పాల్సింది అది ఓం తచ్చు, అది ఓం తచ్చు. మరి ఇప్పుడు అభిషేకం చేసిన తర్వాత ఎవరికన్నా టిఫిన్ ఉన్నదంటే అక్కడ రెడీ ఉన్నది ఇడ్లీ సాంబారు తినచ్చు కూడా ఊకోవచ్చు. అంటే మే మయష్టమే ప్రియంతమే ను కామష్టమే కామష్టమే సోమనసష్టమే భద్రంచమే శ్రేయష్టమే నమస్యష్టమే యశష్టమే భాగష్టమే గ్రంథాటమే భారతాటమే క్షేమష్టమే ధృతిష్టమే విష్పంచమే మహత్తం సంవిష్టమే జ్ఞాత్రంచమే సూష్టమే ప్రదోష్టమే శీలంచమే లయష్టమృదంచమే మృదంచమే జోష్మంచమే నామయష్టమే జీవాదృష్టం దీర్ఘాయుక్తంచమే నవిత్రంచమే భయంచమే సుగంచమే శయనంచమే సుగారమే సుయంచమే. ओम अस्य श्री रुद्रस्य प्रश्नस्य अधोरति अनुष्टुप छन्दः संकर्षण मूर्ति स्वरूपायो सावादित्य परम पुरुषस्य ईशो रुद्रो देवता अग्नि क्रतुजनमेत्युगाय नोयां रुद्रीये जलाभिषेके विनियोगः. श्री रुद्राध्यायस्य श्री रुद्रो देवता एका गायत्री छन्दः त्रिष्टोऽनुष्टवः त्रिसप्तपङ्क्तयः सप्तानुष्टवः द्वे जगत्यौ परमेष्टि ऋषि श्री केदारेश्वर नर्मदेश्वर स्वामी देवता प्रीत्यर्थे अभिषेके विनियोगः. अग्निहोत्रात्मने अंगुष्ठाभ्यां नमः. पूर्णमासात्मने तर्जनीभ्यां नमः. पूर्णमास्यात्मने मध्यमाभ्यां नमः. पूर्णवशमन्नात्मने अनामिकाभ्यां नमः. सोमात्मने कनिष्ठिकाभ्यां नमः. सर्वकृत्मात्मने करदलगणपृष्ठाभ्यां नमः. आत्मने हृदयाय नमः. पूर्णमासात्मने जनसे स्वाहा. पूर्णमास्यात्मने शिखायै वशजो
ूढवृन्दात्मने गवदायुहं ज्योतिष्ठोमात्मने नेत्रत्रयाय विषदो सर्वज्ञत्वात्मने अस्त्राय भटो विद्वन्दः अदध्यानौ అందరూ కూడా చేతులు జోడించాలమ్మా. పార్వతీ పరమేశ్వరుడు గణపతి సుబ్రహ్మణ్య స్వామి వాళ్ళని అందరూ కూడా మంచిగా మనస్సులో ధ్యానం చేసి నమస్కారం చేసుకోవాలి. భూద్భవత్సువరోమితి దిగ్బంధః అదధ్యానౌ ఆపాతాళనభస్థలాంత భువన బ్రహ్మాండమా విస్ఫురదు జ్యోతిస్ఫాటికలింగమౌలిరసత్పూర్ణేందువాతామృతైః హస్తోకాకృతమేకమీశమనిషం రుద్రానువాకాంజపన్ ధ్యాయే దీప్సితసిద్ధయే ధ్రువం విప్రోభిషించేత్ శివౌ బ్రహ్మాండ వ్యాప్తదేహా వజ్రయుక్తా భాసమానా భుజంగైః కంఠే నాగాకవర్తా కలితశిఖరాశ్చండకోదండహస్తాః త్రిక్షారుద్రాక్షమాలా సులలితవపుషా శాంభరా మూర్తిభేదా రుద్రాసే రుద్రసూక్త ప్రకటితగమానయక్షంతు సౌఖ్యం శుద్ధస్ఫటిక సంకాశం శుద్ధ విద్యాప్రదాయకం శుద్ధం పూర్ణం చిదానందం సదాశివమహం భజే. ఓం నమో భగవతే రుద్రాయ. ఓం నమస్తే రుద్రమణ్యవ ఉదౌ ఇషవే నమః. నమస్తే అస్తు ధన్వనే బాహుభ్యాముదతే నమః. యావ ఇషు శివతమా శివం బభూవతే ధనుః శివాశరవ్యాయాతవతయానో రుద్రమృళయా ते रुद्रशिवातनोरघोरा पापगाशिनी तयानस्तन भाषन्तमया गिरिशं काविदाकशी याविषं गिरिशं तहस्ते विपर्ष्यस्तवे शिवाङ्गिरित्रतां गुरुमाहिगोसी पुरुषं जगतो नवदसात्मा गिरिशाच्छावदामसि यथा न सर्वमित्यगलयक्ष्मदो सुमना असतो अभ्यवोदनभिभक्ता प्रथमो दैव्योऽभिषगो अयिङ्गुश्च सर्वाञ्जं भजन् सर्वाश्रयादु धान्यः यस्ताम्रो अरुण उदभद्रुस्सु मङ्गलः एते मा गृत्रा अवितादिक्यश्रिता सहस्रशो वैशाखो एडयेमहे असव्यो असर्पदिनीलग्रीवो विलोहितः ग्रीवाय सहस्राक्षाय मेधुषे अथो ये अस्य तत्त्वादो हन्तेभ्यो करं नमः प्रमुञ्च धन्वनस्वभयोरात्नियोज्यास्तदे अस्तैहवत्पराता भगवो मता अवदत्य धनुष्वगो सहस्राक्षशतेषुधे विशीर्यशल्यानां मुखा शिवो नः सुमना भव विद्यन् धनुक्कपर्दिनो विशल्योपानवानो उदाहन्नस्येषवावुरत्य निषङ्गते याते हेतुम्बेरुत्तमास्ते भवोवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानातदाय धृष्णवे भ्यामुदते नमो बाहुभ्यां तव दन्वने परिते दन्वनो हेतिरस्मान् दुनक्तु विश्वतः यैषुभिस्तवारे अस्मन्निधेहितो नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः. हिरण्यमाहवेदान्ये दिशाञ्जपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः स्वस्पिञ्जराय द्विषीमधीनां पतये नमो नमो भद्रुषाय विद्याभेन्नान पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्य जगदां पतये नमो नमो रुद्राय तदाविने क्षेत्राणां पतये नमो नमः सूताय हन्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वारिजाय कक्षाणां पतये नमो नमो भवन्तये वारिवस्त्रदाय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नगीताय भावते सत्त्वनां पतये नमः विद्याधीनां पतये नमो नमः ककुभाय निषङ्गिणे सेनानां पतये नमो नमो निषङ्गनैषधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायोणां पतये नमो नमो निषेदने परिकरायारण्यानां पतये नमो नमः स्त्रकामिभ्यादिगागो सत्योमुष्टद पतये नमो नमो सिमभ्यो नक्कञ्चरभ्यः प्रकृन्तानां
पदये नमो नमः उत्तीर्णे गिरिधराय कुलञ्चानां पदये नमो नमः इषमध्यादन्वाभिभ्यश्च भो नमो नमः आदन्वानेभ्यः प्रजदनानेभ्यश्च भो नमो नमः आयुष्ठभ्यो विशुद्धभ्यश्च भो नमो नमः षड्भाविद्याभ्यश्च भो नमो नमः आसेनेभ्यः शयानेभ्यश्च भो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च भो नमो नमः तिष्ठद्भ्यो दावद्भ्यश्च भो नमो नमः सभाभ्यः सभापतिभ्यश्च भो नमो नमः अश्वेभ्यस्तपतिभ्यश्च भो नमः नमःभ्यो विद्यन्तेभ्यश्च भो नमो नमः उगनाभ्यस्त्रिगोहदेभ्यश्च भो नमो नमो वृत्सेभ्यो वृत्सपदिभ्यश्च भो नमो नमो व्रातेभ्यो व्रातपदिभ्यश्च भो नमो नमो गणेभ्यो गणपतिभ्यश्च भो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च भो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च भो नमो नमो नदिभ्यो नदेभ्यश्च भो नमो नमो रथेभ्यः रथवदिभ्यश्च भो नमो नमः सेनाभ्यः सेनानिभ्यश्च भो नमो नमः क्षत्रुभ्यः सङ्ग्रहीतृभ्यश्च भो नमो नमस्तक्षभ्यो रथकारेभ्यश्च भो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च भो नमो नमः पुन्दिष्टेभ्यो निषाभ्येभ्यश्च भो नमो नमः इषुकृभ्यो दण्डकृभ्यश्च भो नमो नमो मृगयुभ्यश्वनिभ्यश्च भो नमो नमः श्लभ्यश्लवदिभ्यश्च भो नमः भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः सवर्तिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिरिष्ठाय च नमो मेरुत्तमाय तेरुमते च नमो ह्रस्वाय च वामनाय च नमो भ्राते च वर्षीयसे च नमो वृद्धाय च संवृत्तने च नमो अग्र्याय च प्रथमाय च नमः आशवेताजिराय च नमः शीघ्रियाय च शेभ्याय च नमः ऊर्ण्याय च वस्पन्याय च नमः त्रयोदशाय च द्वेप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जगन्याय च बुद्धियाय च नमः स्वोभ्याय च प्रतिचर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च घल्याय च नमः श्लोक्याय च वधान्याय च नमो मन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरथाय च नमः शूराय च विन्धते च नमो वर्मिणे च वरूधिने च नमो बिल्विने च गवदिने च नमः श्रुताय च श्रुतसेनाय च गङ्गभ्याय च अनन्याय च नमो दृष्टवे च प्रभुषाय च नमो दूताय च प्रहिताय च नमो निषङ्गने तेषु धिमते च नमः तेज्ञीषवेकाय दिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नेत्याय च नमः सूत्याय च सरस्काय च नमो नाट्याय च वैशंसाय च नमः कोप्याय च वृत्ताय च नमो वर्ताय च वृत्ताय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च दप्ताय च नमो वात्याय च वेष्ट्रियाय च नमो वास्तव्याय च वास्तुवाय च हर हर नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शृङ्गाय च वशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शृम्भवे च मयूर्भवे च नमः शृङ्गराय च पयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च गुरुर्याय च नमः पार्याय च वार्याय च नमः प्रदरणाय चोत्तरणाय च नमः आर्याय च नाद्याय च वशिष्ठ्याय च धेन्याय च नमस्तिकत्याय च प्रभात्याय च नमः हिरण्याय च प्रबद्धाय च नमः किंशिलाय च क्षयनाय च नमः कवर्जिने च पुलस्तये च नमो गोष्ठाय च गुट्टाय च नमः तर्काय च गेक्काय च नमः काट्याय च गक्वरेष्टाय च नमः प्रणय्याय च निवेष्टाय च नमः पांसत्याय च रजस्काय च नमः शुष्काय च अरित्याय च नमो लोक्याय च लक्ष्याय च नमः ऊर्ण्याय च सूर्ण्याय च नमः पर्ण्याय च पर्णशत्याय च नमो पगुरमानाय च विघ्नते च नमः आक्षिदते च प्रक्षिदते च नमो किरकेभ्यो देवानां हृदयेभ्यो नमो विक्षेणकेभ्यो नमो विजन्भक्केभ्यो नमः आनीर्अतेभ्यो नमः आमीभक्केभ्यः द्रापेयं फलस्प
चतुष्पदे दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मा रोमो येषां किञ्चनामवतु रुद्रशिवा तनो शिवा विश्वा भेषजे शिवा रुद्रस्य भेषजे तया नो मृतजीवसे वागो रुद्राय तपसे कपर्दिने क्षयद्वीराय प्रभरामहे मधु यथा अश्यमधद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन् अनादुरो नो रुद्रो तनो मयस्कृतिक्षयद्वीराय नमसा विधेमते सत्यं च योत्तमनुराजते पिता तदस्याम तव रुद्रप्रणीतो मानो महान्त उदमानो अर्धकन्मानमुक्षन्त उदमानमुक्षितम् मानो मधीपितरं मोदमातरं दयामानस्तनुवो रुद्ररीरिषः स्तोचेतनये मान आयुषमानो घोषमानो अश्वेश्वरीरिषः वीरान्मानो रुद्रभावितो वदेन विश्वन्तो नमसा विधेमते आराप्ते गोघ्नौतपूरुषज्ञे क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षाजनो अभिजदेव ब्रूह्यधाजमश्यन्म यच्चद्विवरः सुरङ्गतसदं युवानं मृगन्न भीममुपहत्वमुग्रं वृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मिन्निव बन्धुसेना परिणो रुद्रस्य हेतुर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरामगमभ्यस्तनुष्ममेध्वस्तोकायतनयाय वृणया उत्तम शिवो न सुमना भव परमे वृक्षायुधं निधाय कृत्तिं वसान आजर्पिनाकं बिभ्रजागहि विलोहितनमस्ते अस्तु भगवः यास्ते सहस्रगोहेतयोग्यमस्मन्निव बन्धुताः सहस्राणि सहस्रधा बाहुवोस्तव एतयः तासामीहानो भगवत्परातेनामुखा क्रुधे सहस्राणि सहस्रशो ये रुद्रादिभूम्याः तेषागो सहस्रयोजने वधन्वानि तन्मसि अस्मिन्महत्यर्णवेत्तरिक्षे भवाधि नीलग्रीवाश्रिकण्ठा सर्वाधाख्यमातरा नीलग्रीवाश्रिकण्ठा देवगो रुद्रा उपश्रिताः ये वृक्षेषु सुस्मिन्दरा नीलग्रीवा विलोहिताः भूतानामधिपतयो विशिखासक्तवर्धिनः सन्तु पात्रेषु वचो जनान्नो ये तथाम्बधिरक्षयैरवृदायव्युधः ये तीर्थानि प्रचरन्ति श्रुतावन्तो निषङ्गिणः एतावन्तश्च भूयागोंसश्च दिशा रुद्राविदस्थिरे तेषागो सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि ये चामन्दम्बाद वर्षविषमस्तेभ्यो दश प्रादि दश दक्षिणा दश प्रदीचीर्दशोदीचीर्दशोद्वास्तेभ्यो नमस्ते नो मृडयन्तु तेयं विष्णु यश्च नो द्वे स्थितं भोजं भेददामि विदामहे सुगन्धिं पुष्टिवर्धनौ उर्वाकुमिव बन्धनान् मृत्योर्मुक्षे यमामृता यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु एते सहस्रमयितं पाषा मृत्योर्मत्याय अन्तमे तान् यज्ञस्य मायया सर्वानवेजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरसरित्रोमाभिषांसक तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो अन्ना विष्णो सजोषसे वावर्धन्तु भाङ्गिरः युम्नैर्वाजेभिरागतम् बालस्तमे प्रथमस्तमे प्रयदिस्तमे प्रविदिस्तमे धीरिस्तमे गजस्तमे स्वरस्तमे चोगस्तमे श्रावस्तमे श्रुतिस्तमे ज्योतिस्तमे सुवस्तमे प्राणस्तमे पानास्तमे व्यानस्तमे दुष्टमे चित्तंचम आदेकंचमे वाक्तमे चक्षुत्मनस्तमे चक्षुत्तमे श्रोत्रंचमे दक्षस्तमे बलंतम ओदस्तमे प्रातम आयस्तमे जरातम आत्मातमे तनुस्तमे सर्वतमे वर्मतमेऽङ्गानितमे स्थानितमे परोगोजतमे शरीरानितमे वैश्यञ्जमाधिपत्यञ्जमे मञ्जुष्टमे भामष्टमे मष्टमेऽम्भष्टमे जेमातमे महिमातमे वदिमातमे प्रथवातमे वृष्णातमे द्राघुयातमे वृद्धञ्जमे वृद्धिष्टमे सत्यञ्जमे श्रद्धातमे जगच्चमे धनञ्जमे वशष्टमे द्विशिष्टमे क्रीडातमे बोधष्टमे धातञ्जमे दृश्यमानञ्जमे सूक्तञ्जमे सुकृतञ्जमे चित्तञ्जमे वेद्यञ्जमे भूतञ्जमे
मे भविष्यच्च मे सुगञ्च मे सुमधञ्च मरुद्धञ्च मरुद्धिश्च मे युक्तञ्च मे युक्तिश्च मे मदिश्च मे सुमदिश्च मे मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सोमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यजश्च मे भगश्च मे द्रविणञ्च मे यन्ताच मे भर्ताच मे क्षेमश्च मे धोधश्च मे वित्तञ्च मे महश्च मे संवृत्त मे ज्ञात्रञ्च मे सोच्च मे प्रसोच्च मे सेवञ्च मे लयश्च मरुतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे देवातश्च मे दीर्घायुष्मञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सुषाच मे सुदिनञ्च मे सुवृताच मे भयश्च मे रसश्च मे घृतञ्च मे मधुच मे सद्भिश्च मे सवीजिश्च मे कृषिश्च मे वृष्टिश्च मे दयित्रञ्च अमुद्भिद्यञ्च मे रजिश्च मे रागश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुज मे प्रभुज मे बहुज मे भोगिश्च मे पूर्णञ्च मे पूर्णधरञ्च मे क्षुतिश्च मे पूजवाश्च मे नञ्च मे क्षुश्च मे प्रीहयश्च मे जवाश्च मे पाशाश्च मे तिलाश्च मे मुद्गाश्च मे फल्वाश्च मे गुरुभूमाश्च मे मुसुराश्च मे प्रियङ्गमश्च मे नमश्च मे श्यामादा आश्च मे नीवाराश्च मे हिरण्यञ्च मे यच्च मे श्रीरञ्च मे प्रभुश्च मे श्यामञ्च मे लोहञ्च मे अग्निश्च मे आवश्च मे देवश्च मे कर्मश्च मे शुक्तिश्च मे अर्धश्च मे एवश्च मे इदिश्च मे गदिश्च मे इन्द्रश्च मे सरस्वतीच इन्द्रश्च मे पूषाच इन्द्रश्च मे बृहस्पतिश्च इन्द्रश्च मे मित्रश्च इन्द्रश्च मे वरुणश्च इन्द्रश्च मे त्वष्टाच इन्द्रश्च मे धाताच इन्द्रश्च मे विष्णुश्च इन्द्रश्च मे श्विनौच इन्द्रश्च मे मरुदश्च इन्द्रश्च मे विश्वेच मे देवा इन्द्रश्च मे पृथिवीच इन्द्रश्च मे अन्तरिक्षञ्च इन्द्रश्च मे द्यौश्च इन्द्रश्च मे दिशश्च इन्द्रश्च मे मूर्धाच इन्द्रश्च मे प्रजापतिश्च इन्द्रश्च मे दोषश्च मे रश्मिश्च मे दाभ्यश्च मे धिपतिश्च मौभागोषश्च मे अन्तर्यामश्च मयेन्द्रवायवश्च मे मैत्रा वरुणश्च माश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थेष्वानरश्च मरुदग्रहाश्च मे जिग्राह्याश्च महेन्द्राग्नश्च मे महेन्द्रश्च मादित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे स्मरवश्च उमरवाश्च मे धिजवनेज मे द्रोणगलश्च मे वायव्यानिज मे पुराश्च मे पददाश्च मे बृहश्च मे स्मजाकारश्च मे अग्निश्च मे धर्मश्च मे अर्कश्च मे सूर्यश्च मे चक्वरे रङ्गुलयोधिश्च मे यज्ञेन कविश्च मे त्रिजवीच मे दित्यवाच्च मे दित्यौहीच मे पञ्जाबिश्च मे पञ्जाबीच मे त्रिवत्सश्च मे त्रिवत्साच मे दुर्जवाच्च मे दुर्यौहीच मे पष्ठवाच्च मे पष्ठौहीच मे उक्षाच मे वशाच मे रुषहश्च मे देहश्च मे सत्त्वाञ्च मे भेदुश्च आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पतां ज्ञानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रे यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाक् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एकादशमे तिस्रष्टमे पञ्चदशमे सप्तदशमे नवदशमे एकादशमे त्रयोदशमे पञ्चदशमे सप्तदशमे नवदशमे एकविंशतिष्टमे त्रयोविंशतिष्टमे पञ्चविंशतिष्टमे सप्तविंशतिष्टमे नवविंशतिष्टमे एकत्रिंशत्तमे त्रयस्त्रिंशत्तमे चतुस्रष्टमे अष्टौतमे द्वादशतमे षोडशतमे विंशतिष्टमे चतुर्विंशतिष्टमे षड्विंशतिष्टमे द्वात्रिंशत्तमे षट्त्रिंशत्तमे चत्वारिंशत्तमे चतुश्चत्वारिंशत्तमे ष्ठाचत्वारिंशत्तमे वाचश्च प्रथमश्च शिजश्च सुरश्च भूर्धायव्यश्नियश्चान्यायनश्चान्यश्च भुवनश्च भुवनश्चाधिपतिश्च इदामेव पूर्वमनव्यजनेर्बृहस्पतिरुक्थापदानि समोऽपि अद्विश्वे देवास्तूर्णोक्तवान् पृथिविमा धर्माणि मधुगणिष्ये मधुगणिष्ये मधुरक्षामि मधुरवदिष्यामि मधुमतीं देवीं शांति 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 अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने शिरसे स्वाहा चातुर्मास्यात्मने शिखायै वषधा
निर्मलपशुबन्धात्मने कवचायं ज्योतिष्टोमात्मने नेत्रत्रयाय भूषित सर्वक्रत्वात्मने अस्त्राय पद निषदिग्विभोगाः अमृताभिषेकोऽस्तु शान्ति पुष्टिस्तुश्चेष्टास्तु श्री केदारेश्वर स्वामिने नमः नर्मदेश्वर स्वामिने नमः अभिषेक स्नानं समर्पयामि अभिषेक स्नानानन्तरेण प्रतिष्ठापनार्थे यागं यज्ञाय यागं यज्ञपदये दैवी स्वस्तिरस्वरः स्वस्तिर्मानुषेभ्यः ॐ सञ्जिगारुभेवरो नमस्तुद्विपदे सञ्जलुष्मरे ॐ शान्तिः ఓం నమ శివాయ జనరస మరి మన యజ్ఞం చూసే కార్యకర్తలకు తెలియపరచలేనుగా ఎవరి నెంబర్ వాళ్ళకి ఇచ్చేసి నెంబర్ ఒక 10 నిమిషాల్లో అభిషేకం అవుతుంది, భగవంతుడికి ఆర్తి అవుతుంది, యజ్ఞం కూడా ప్రారంభమవుతుంది. కాబట్టి ఎవరికి వచ్చిన నెంబర్ వారు ఒక కూర్చొని చేయాలా. ఎవరెవరికి నెంబర్ రాలేదో వాళ్ళందరూ కూడా తెలియపరచుకొని చేసుకున్నాలి. ఎక్కడ కూర్చునే దంపతులు అక్కడ కూకోవాలి. అది ఏం తెచ్చారు. श्रीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः मूर्धं जिगादनेहरं तन्नो अस्तु द्विपदे सञ्चलिष्पदे ॐ शान्तिः शान्तिः ॐ सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् सहोमिषमारुत्वा अत्यधिकर्दशाङ्गुलं पुरुष एवेदं सर्वं यद्भूतं यच्छ्रवयम् उदाहरणतत्त्वस्यैषाणः इदमेनातिरोहते एकावारस्य महिमा अथो अध्यायागश्चपूरुषः पादो सर्वस्मा भूतानि सुपादस्यामृतन्ते त्रिपादोर्ध्वदे पुरुषः पादो तेहाभवत् पुनः विश्वव्यक्रामत् शासनानशने अभि तस्मात् विराजजायत विराजो अधिपूरुषः तदा तो अत्यरिष्टः पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतं वदा सन्तोऽस्यासीराज्यं येष्व इमस्तर्भविः तमतास्यासंवृधयः त्रिसप्तसमिरकृताः देवा यद्यज्ञं नन्वानाः अबद्धं पुरुषं वसुं परियज्ञं बलिः सुप्रोक्षन्न पुरुषं जातमग्रतः तेन देवाः यजन्त साध्यारुषयस्ये तस्मात् यज्ञात् सर्वभूतः सम्भृतं वृषराज्यं पशोभिता कृष्णक्रेवायव्यारो आरण्यानि ग्राव्याश्चये तस्मात् यज्ञात् सर्वभूतः प्रजस्सावायज्ञे सन्दांसयज्ञे तस्मात् यजस्तस्मादजायत तस्मादश्नाजायन्त एकेशो भयादरः गावो भजन्ते तस्मात् जाता गावयः यत्पुरुषं यदभुः कलिभाव्यकल्पयन् भङ्गिमस्य बाहु साहूरूपादामुच्छेदे ब्राह्मणो गर्भासीत् बाहुराजन्यकृतः ऊरुदस्य गौरीश्यः तस्यावो शूद्रो अजायत चन्द्रमामनसो जातः तथो सूर्यो अजायत पुरादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्यासीदन्तरिक्षो शीर्षो द्योसवन्तरा पद्याम्भोरतिशश्रोत्रादु तथा लोकागुणकल्पयन् वेदाहमेदं पुरुषं महान्तरोः आदित्यवन्वन्तमसुभारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन्यदाश्रेत् दाताभुरस्ताद्यमुदाजहार शर्करप्रविद्वान् परिषष्टदस्रः तमेवं विद्वान् अमृतयः भवति नान्यः पन्थायाय विद्यते यज्ञेन यज्ञैर्देवाः तानि भरतानि प्रथमान्यासन्न ते हनागं महिमानस्वरन्ते यत्र पूर्वे साध्यावन्ति देवाः अभिजसम्भ्रोरः पृथिव्यैरसाश्च विश्वकर्मणः समवन्दराहि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वाजानमग्रे वेदाहमेदं पुरुषं महादयो आदित्यवर्णन्तमसम्परस्तात् तमेवं विद्वानमृतयः भवति नान्यः पन्था विद्यते यथा
प्रजापतिश्चरति गर्भे अन्धः अजायमानो बहुधा विजायते तस्य वीरः परिजानन्धियोनिमो मरीचीनां पदमिच्छन्ति वेदतः यो देवेभ्यः पदवी यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुद्राय ब्राह्मये ऋतं ब्राह्मण्यनयन्दः देवागरे तद्ब्रुवन् यस्वैवं ब्राह्मणो विद्यात् तस्य देवा संवदे श्रीष्ठदे लक्ष्मी धवन्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् ईक्षं मलिधारा अमुं मलिधारा सर्वं मलिधारः तत्संयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्यगारुभेदो छन्दो अस्तु द्विपदे चन्द्रपुष्पदे ॐ शान्ति शान्ति शान्तिः हिरण्यवर्णां हरिणीं सुवर्णरत्नजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो भवामः तां महामह जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं विन्देयं गावश्वं पुरुषारहम् अश्वपूर्वां रथवत्यां हस्तिनाथप्रबोधिनीं श्रियं देवीं वर्पये श्रीर्मा देवीं सदां कामोरां हिरण्यप्राकारामार्द्रान्वलन्दीं तृप्तां दर्पयन्दीं पद्मे स्थितां पद्मवर्णां तावयोर्पये श्रियं चन्द्रां प्रभासां यशसाज्वलन्दीं श्रियं लोके देवदुष्टामुदारां तां पद्मीं शरणां प्रमध्ये लक्ष्मीर्मे नश्यतां त्वां नृणे आदित्यवर्णे तमसोऽधिघातो वनस्पतिस्तव वृक्षोऽधविल्वः तस्य फलानितपसानुदन्तु मायान्तरायां च भाग्यालक्ष्मीः उभयितुमां देव सखकीर्तिष्टमहिना सह प्रादुर्भूतोऽस्मातु मे पृथ्वीभासावराञ्ज्येष्ठा लक्ष्मीर्नादयाम्यहम् अभूदेवप्रतिजा सर्वान्यरुणवेप्रभाव गन्धद्वारान्तुराधजान् नित्यमुष्टाङ्गरीषणी ईश्वरेको सर्वभूतानान्तरामिहोपये श्रियम् श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु मनरकाममाकोदिं वागसत्यमहीमहे पशूनां रूपमन्यस्य मिश्रीश्रयदायः कर्दमेन प्रजा भूता वै सम्भवकर्दमा श्रियं वासय मे कुले मातरं पद्ममाली आहस्रजन्तु स्निग्धानि चिक्रीतवत मे गृहे विजदेवीं मातरं श्रियं वासय मे कुले आहारां यष्करणीं पुष्टिं सुवर्णा हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो भवावः आर्द्रां यष्करणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो भवावः तामावह जातवेदो लक्ष्मीमवतारीं यस्यां हिरण्यं प्रभूतं गावो दास्योष्मा विन्देयं पुरुषाणहम् यश्रुतः प्रयतो भूत्वा दुहुयादाज्यवन्वहम् श्रियः पञ्चदशगञ्जा श्रीकामः सततञ्जवे महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये पशुपतये नमो नमः सद्योदानं प्रज्ञामि सद्योदादाय वै नमो नमः भवे भवेनादि भवे भवस्तमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतरमणाय नमो नमोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वजर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिः ब्रह्मणोऽधिपतिः ब्रह्मा शिवो सुवर्णाभिषेको वस्तु रत्नाभिषेको वस्तु वज्रवैढूर्याभिषेको वस्तु शांति पुष्टिः तुष्टिश्चास्तु अभिषेकस्नानं समर्पयामि।
प्रतिष्ठापनार्थे आभरणार्थे वस्त्रार्थे उपवीतार्थे अक्षदां समर्पयामि विलेपनार्थे श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठं चन्दनं प्रतिगृह्यताः श्रीखण्डनं समर्पयामि अहिर्वभोगैः पर्येति बाहुञ्जायादीनं परिबाधमानः कुङ्कुमसौभाग्यद्रव्यं समर्पयामि परिमलद्रव्यं समर्पयामि मृगालोद्भवपत्रपुष्पैस्तु पूजयामि कुलदण्डनं అయ్యగారు नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्याम् అందరు పోసిండు మీరే ఇదిగో తీస్తాడు नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चिविष्णुन्द्रसुमोदिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्याम् ఆపేనా నీళ్ళు ఆపేనా श्रीखण्डं शङ्करं दिव्यं गन्धाढ्यं सुमनोहरं परमश्रेष्ठानन्दं प्रतिगृह्यताम् श्रीनर्मदेश्वरस्वामिने नमः श्रीशङ्करं गन्धं समर्पयामि परिमलद्रव्यं समर्पयामि मृगालोद्भवपत्रं पूजयामि विलेपनार्थे हरिद्रादि पुष्पमालिकां समर्पयामि अथ नामार्चन पूजा ओम शिवाय नमः ओम महेश्वराय नमः ओम शंभवे नमः ओम पिनाकिने नमः ओम शशिशेखराय नमः ओम वामदेवाय नमः ओम खड्गांगिने नमः ओम विष्णुवल्लभाय नमः ओम श्रीविष्टाय नमः ओम अंबिकानाथाय नमः ओम श्रीकंठाय नमः ओम भक्तवत्सलाय नमः ओम भाय नमः ओम कृपानिधये नमः ओम भीमाय नमः ओम
पद्मये नमः ॐ जटाधराय नमः ॐ कैलासवासिने नमः ॐ कवचिने नमः ॐ कठोराय नमः ॐ त्रिपुरान्तकाय नमः ॐ वृषाङ्गाय नमः ॐ वृषभारूढाय नमः ॐ भस्मोद्धूलितविग्रहाय नमः ॐ सामप्रियाय नमः ॐ स्वरवयाय नमः ॐ त्रयीमूर्तये नमः ॐ अनीश्वराय नमः ॐ सर्वज्ञाय नमः ॐ परमात्मने नमः ॐ सोमसूर्याग्निलोचनाय नमः ॐ हविषे नमः ॐ यज्ञमयाय नमः ॐ सोमाय नमः ॐ पञ्चवक्त्राय नमः ॐ सदाशिवाय नमः ॐ विश्वेश्वराय नमः ॐ वीरभद्राय नमः ॐ गणनाथाय नमः ॐ प्रजापतये नमः ॐ हिरण्यरेतसे नमः ॐ दुर्धर्षाय नमः ॐ गिरीशाय नमः ॐ गिरीशाय नमः ॐ अनघाय नमः ॐ भुजङ्गभूषणाय नमः ॐ भर्गाय नमः ॐ गिरिधन्विने नमः ॐ गिरिप्रियाय नमः ॐ कृत्तिवाससे नमः ॐ गुराराधये नमः ॐ भगवते नमः ॐ प्रमथाधिपाय नमः ॐ मृत्युञ्जयाय नमः ॐ सूक्ष्मतनवे नमः ॐ जगद्व्यापिने नमः ॐ जगद्गुरवे नमः ॐ योगदीशाय नमः ॐ महासेनजनकाय नमः ॐ चारुविक्रमाय नमः ॐ रुद्राय नमः ॐ भूतपतये नमः ॐ स्थानवे नमः ॐ अहिर्बुद्ध्याय नमः ॐ दिगम्बराय नमः ॐ अष्टमूर्तये नमः ॐ अनेकात्मने नमः ॐ सात्विकाय नमः ॐ शुद्धविग्रहाय नमः ॐ शाश्वताय नमः ॐ खण्डपरशवे नमः ॐ अजाय नमः ॐ वासविमोचकाय नमः ॐ गुणाय नमः ॐ पशुपतये नमः ॐ देवाय नमः ॐ महादेवाय नमः ॐ अव्ययाय नमः ॐ हरये नमः ॐ पुरुषदन्तभिदे नमः ॐ अव्यग्राय नमः ॐ रक्षाध्वरहराय नमः ॐ हराय नमः ॐ भगनेत्रभिदे नमः ॐ अव्यक्ताय नमः ॐ सहस्राक्षाय नमः ॐ सहस्रपदे नमः ॐ अववर्गप्रदाय नमः ॐ अनन्ताय नमः ॐ तारकाय नमः ॐ परमेश्वराय नमः पुष्पैस्तु पूजयामि धूपमाग्रापयामि वनस्पतिर्भवे दिव्यैर्नामागन्धे सुसंविदम् आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यता धूपमाग्रापयामि साध्यं त्रिमर्त्यसंयुक्तम् अग्निना योजितं मया मङ्गलं देवं त्रैलोक्यतिमिरापहां प्रयच्छामि देवाय परमात्मने कायमानरकाद्वारा दिव्यज्योतिर्नमोऽस्तु ते दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि नैवेद्यं प्रोक्षा सत्यं वर्तेन परिशङ्कामि अमृतमस्तमृतोपस्तरणमसि स्वाहा ॐ प्राणाय स्वाहा अपानाय स्वाहा ॐ ज्ञानाय स्वाहा पुराणाय स्वाहा ॐ समानाय स्वाहा ब्रह्मणे नमः नैवेद्यं निवेदयामि मध्ये मध्ये उदकपानीयं समर्पयामि हस्तप्रक्षालनं मुखप्रक्षालनं पादप्रक्षालनं समर्पयामि करोद्विवर्धनार्थे चन्दनं समर्पयामि मुखवासार्थे ताम्बूलं समर्पयामि हिरण्यमुद्रदक्षिणार्थे अक्षतानि व्यावाहिकद्रव्यदक्षिणा समर्पयामि अथ मङ्गलनीराजनदीपाम् ॐ घोरेभ्यो घोरेभ्यो घोरघोरफलेभ्यः सर्वेभ्यः रक्षां नमस्कारं करोमि मन्त्रपुष्पाञ्जलिः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो सर्वविद्यानामीश्वर सर्वभूतानि समर्पयामि नमस्कारौ अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वर नमस्कारं समर्पयामि छत्रमाच्छादयामि चामराभ्यां बीजयामि अयकुशम् यस्य स्मृत्याजनामोक्तारः पूजाक्रियाशु न्यूनं सम्पोरणां याति सद्यो वन्दे तमस्तुतौ అందరూ చెప్పాలి మంత్రహీనం క్రియాహీనం పరిపూర్ణం తదస్తు మే అనయాదృత పూజనేన భగవాన్ సర్వాత్మకః సర్వం శ్రీ కేదారేశ్వర స్వామి దేవత నర్మదేశ్వర స్వామి దేవత
दिव्यचरणारविन्दार्पणमस्तु प्रार्थयेत् अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वर आवाहनं न जानामि न जानामि विसर्जनं पूजाविधिं न जानामि क्षमस्व परमेश्वर सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जयिन्यां महाकालं ओङ्कारं महेश्वरं परेयां वैद्यनाथं च राकिन्यां भीमशङ्करं सेतुवन्देतुरामि जगदम्ब विश्वपालिनी माता की नमः पार्वतीपतये हर हर महादेव लक्ष्मी रमण गोविंद अवधूत चिंतन श्री गुरुदेव स्वामी शरणमయ్యప్ప అమ్మ భక్తవాసులందరికీ కూడా మనవి